हरिः ॐ त्रीणि पदाब्धिचक्रमे विष्णुरगोपादाभ्यः अतो धर्मानि धारयन् सदा सर्वदा रामसन्निध आहे मना सज्जना सत्यशोधो निपाहे अखंडित भेटे रघुराजयोगो मना सांडिरे मीपणाचा वियोगो। ध्यान आवाहनार्थे अक्षदां समर्पयामि। अथ चन्दनं त्वां गन्धर्वा अखणंस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विदमान्यक्ष्मादमुच्यतो। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षदाम् अर्पयेत। अक्षन्नमे मदन्तैषवप्रिया अधोखत अस्तोखत स्वभानवो विप्राणविष्टयामते जो जान्वेन्द्रते हरे। अक्षदां समर्पयामि। नानापरिमलसकलसौभाग्यमङ्गलद्रव्यम् अर्पयेत। अहिरिव भोगैः प्रजेते बाहुञ्जाय हेतिं परिवादमानः हस्तगणो विश्वाभ्वयोनान् विद्वान् भूमां भूमागुसम्परिपा तुविश्वतः सौभाग्यद्रव्यं समर्पयामि। अथ पुष्पम् अर्पयेतो। जहा फलिनीर्जा अफला अभुकपाजाश्च भुक्बिनीः बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगोहसः ऋतुकालोद्भवप्राप्तपुष्पम् अर्पयामि। तत्पश्चात् महानैवेद्यं निवेदयामि। अन्नपतेन्नस्य नो देशणमेव स्यष्कमिनः प्रप्रदातारन्तारिख ऊर्जन्नो धेहि द्विपदे चतुःपदे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुदरां प्रादर्श ग्रासमुद्रायां ऋतन्त्वा सत्येन परिसिञ्चामि। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पाणिं समर्पयामि। पुनरनैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वकं नमस्करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।